अथ 25 सर्गः। अथ तासाम् वदन्तीनाम् परुषम् दारुणम् बहु राक्षसीनाम सौम्यानाम् रुरोदजनकात्मजा। एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामम् खादत माम् सर्वा न करिष्यामि वो वचः। सा राक्षसीमध्यगता सीतासुरसुतोपमा न शर्मलेभे शोकार्ता रावणेनेव भर्त्सिता वेपते स्माधिकम् सीता विशन्तीवाङ्गमात्मनः वने यूथपरिभ्रष्टा मृगीकोकैरिवार्दिता सात्वशोकस्य विपुलाम् शाखामालम् व्यपुष्पिता चिन्तयामास शोकेन भर्तारम् भग्नमानसा सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनाम् भयत्रस्ता विवर्णवदनाभवत् तस्याः सा दीर्घबहुला वेपन्त्याः सीतया तदा ददृशे कम्पिता वेणी व्यालीव परिसर्पति सा निःश्वसन्ती शोकार्ता कोपोपहत चेतना आर्ता व्यसृजदश्रूणि मैथिली विललाप च हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हाश्वश्रूर्मम कौसल्ये हा सुमित्रेति भामिनी लोकप्रवादः सत्योऽयम् पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युस्त्रिया वा पुरुषस्य वा यत्राहमाभिः क्रूराभिः राक्षसीभिरिहार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता भर्तारम् तमपश्यन्ती राक्षसी वशमागता सीदामि खलु शोकेन कूलम् तोयहतम् यथा तम् पद्मदलपत्राक्षम् सिंहविक्रान्तगामिनम् धन्याः पश्यन्ति मे नाथम् कृतज्ञम् प्रियवादिनम् सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णम् विषमिवास्वाद्य दुर्लभम् मम जीवनम् कीदृशम् तु महापापम् मया देहान्तरे कृतम् तेनेदम् प्राप्यते घोरम् महादुःखम् सुदारुणम् जीवितम् त्यक्तुमिच्छामि शोकेन महता वृता राक्षसीभिश्च रक्षन्त्या रामो नासाद्यते मया धिगस्तु खलु मानुष्यम् धिगस्तु परवश्यता न शक्यम् यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 25 सर्गः।